कञ्चादपत्राय तलोचनाय कर्णापदं सोज्ज्वलकुण्डलाय कारुण्यपात्राय सुवंशजाय नमोऽस्तु रामाय सलक्ष्मणाय विद्युन्निभाम्भोदसुविग्रहाय विद्याधरै संस्तुतसद्गुणायताराय विरोधिहत्रे नमोऽस्तु रामाय सलक्ष्मणाय संसक्तदिव्यायुधकार्मुकाय समुद्रगर्वापहरायुथाय सुग्रीव मित्राय सुरारिहन्द्रे नमोऽस्तु रामाय सलक्ष्मणाय पिताम्बरालङ्कृतमद्यगाय पितामहेन्द्रामरवन्दिताय पित्रे स्वभक्तस्य जनस्य मात्रे नमोऽस्तु रामाय सलक्ष्मणाय नमो नमस्ते नमस्तेऽखिलपूजिताय नमो नमस्तेन्दुनिभाननाय नमो नमस्ते रघुवंशजाय नमोऽस्तु नमो रामाय सलक्ष्मणाय इमानि पञ्चरत्नानि त्रिसन्ध्यं यप्पडे नर सर्वपापविनिर्मुक्ता स याति परमां गतिम्